अहमेव परं ब्रह्म अहमेव सदाशिवः अहमेव हि चिन्मात्रम् अहमेव हि निर्गुणः अहमेव हि चैतन्यम् अहमेव हि निष्कला अहमेव हि शून्यात्मा अहमेव हि शाश्वतः अहमेव हि सर्वात्मा अहमेव हि चिन्मयः अहमेव परं ब्रह्म अहमेव महेश्वरः अहमेव जगत् साक्षी अहमेव हि सद्गुरु अहमेव हि मुक्तात्मा अहमेव हि निर्मला अहमेवोक्ता अहमेव हि शङ्करः अहमेव हि महाविष्णुरहमेव चतुर्मुखः अहमेव हि शुद्धात्मा ह्यहमेव ह्यहं सदा अहमेव हि नित्यात्मा अहमेव हि मत्परः अहमेव मनोरूपम् अहमेव हि शीतलः अहमेवान्तर्यामी च अहमेव परेश्वरः अहमेव परं ब्रह्म अहमेव सदाशिवः अहमेव हि चिन्मात्रम् अहमेव हि निर्गुणः अहमेव हि चैतन्यम् अहमेव हि निष्कलः अहमेव हि शून्यात्मा अहमेव हि शाश्वतः अहमेव हि सर्वात्मा अहमेव हि चिन्मयः अहमेव परं ब्रह्म अहमेव महेश्वरः अहमेव जगत् साक्षी अहमेव हि सद्गुरु अहमेव हि मुक्तात्मा अहमेव हि निर्मला अहमेवोक्ता अहमेव हि शङ्करः अहमेव हि महाविष्णुरहमेव चतुर्मुखः अहमेव हि शुद्धात्मा ह्यहमेव ह्यहं सदा अहमेव हि नित्यात्मा अहमेव हि मत्परः अहमेव मनोरूपम् अहमेव हि शीतलः अहमेवान्तर्यामी च अहमेव परेश्वरः अहमेव परं ब्रह्म अहमेव सदाशिवः अहमेव हि चिन्मात्रम् अहमेव हि निर्गुणः अहमेव हि चैतन्यम् अहमेव हि निष्कलः अहमेव हि शून्यात्मा अहमेव हि शाश्वतः अहमेव हि सर्वात्मा अहमेव हि चिन्मयः अहमेव परं ब्रह्म अहमेव महेश्वरः अहमेव जगत् साक्षी अहमेव हि सद्गुरु अहमेव हि मुक्तात्मा अहमेव हि निर्मला अहमेवोक्ता अहमेव हि शङ्करः अहमेव हि महाविष्णुरहमेव चतुर्मुखः अहमेव हि शुद्धात्मा ह्यहमेव ह्यहं सदा अहमेव हि नित्यात्मा अहमेव हि मत्परः अहमेव मनोरूपम् अहमेव हि शीतलः अहमेवान्तर्यामी